नमस्ते प्रिय प्रेक्षकाः, अथ श्रीमदा वेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः कर्मसन्न्यासयोगमिति पञ्चम अध्यायात् समुद्धृतः एकविंशतितमः श्लोकः अहमत्र पठामि। बाह्यस्पर्शेषु असक्तात्मा विन्दत्यात्मनि यत् सुखं स ब्रह्मयोगयुक्तात्मा सुखमक्षय्यमश्नुते। अथ पदच्छेदः। बाह्यस्पर्शेषु असक्तात्मा विन्दति आत्मनि यद् सुखं सः ब्रह्मयोगयुक्तात्मा सुखम् अक्षय्यम् अश्नुते। अतः परम् अन्वयः। बाह्यस्पर्शेषु असक्तात्मा आत्मनि यद् सुखं विन्दति ब्रह्मयोगयुक्तात्मा सः अक्षय्यं सुखम् अश्नुते। अन्ते श्लोकस्य सारांशश्च। मुक्तः भौतिकबाह्येन्द्रियेषु आसक्तः न भवति। समाधिं प्राप्तः सः आत्मनि एव सुखम् अनुभवति। परमतत्त्वे एकाग्रतां प्राप्य सः परमानन्दम् अनुभवति च इति श्लोकस्य सारांशः। धन्यवादः।